श्रीकरी साध्वी शरच्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरपत्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। नीरागारागमथनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममताहन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निस्संशया संशयघ्नी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचारशमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटियोगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मनागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभसहोदरी। उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। आब्रह्मकीटजननी वर्णाश्रमविधायिनी। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्तसिन्दूरी कृतपादाब्जधूलिका। सकलागमसन्दोहशुक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपविवर्जिता। ह्रीङ्कारी ह्रीमती हृद्या योपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणि मेखला। रमा रागेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकला। कदम्बकुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचिनी। संहृता शेषपाखण्डा सदाचारप्रवर्तिका। तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिका। तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्ततिः। परा प्रत्यक्षितीरूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्याणपीठनिलया बिन्दुमण्डलवासिनी। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। नित्या षोडशिका रूपा श्रीकण्ठार्थशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेश नयनकुमुदाह्लादकौमुदी। भक्तहार्दतमोभेदभानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। तद्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निःसीममहिमा नित्ययौवनामदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलकण्डभूः। चन्दनद्रवदिग्धाङ्गी चाम्बेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः। शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोकी त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी सुभ्रुशोभना नायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादिप्रहरणा वदनैकमन्विता। पायसान्नप्रिया स्वस्था पशुलोकभयङ्करी। अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी। अनाहताब्जनिलया शिवा भावदनद्वया। दंष्ट्रोत्प्रलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया। महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदत्रयसंयुता। वज्रादिकाधोपेता पर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुणान्नप्रीतमानसा। समस्तभक्तसुखदा डाकिन्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगता चतुःक्रमनोहरा। शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता। दध्यन्नासक्तया काकिनीरूपधारिणी। मूलाधारा मुक्तरूढा पञ्चवक्त्रास्थिसंस्थिता। अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्तिवर्णानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। हरिद्रान्नैकरसिका हाकिनीरूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजार्जिता बन्धमोचनी बन्धुरालका। विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी राणिनी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी। माध्वीपानालसामत्ता मातृकावर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करी भूतकमला कोटिसेविता। शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुःप्रभा। हृदयस्थानविप्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। ह्रीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी।